जौतुक प्रथा उपरि एकं नाटकं प्रस्तुत कुर्मः तथा प्रविशति करतालाभ्यं अर्जयन्ति पञ्चवर्ष देशीय बालिका समप्रभा क्रियते विद्यालय गमनवेला अम्बाते नागमिष्यामि विद्यालयम् अयि किमिदत् कथयसि विद्यालयस्तु गन्तव्ये तव प्रतिदिनम् विमले विमले अयि दुष्टे पुत्रं उत्थासि केतकाले श्रद्धामयामि यं मम स्वश्रुः सदैव मम भक्तिभिः मां कटुवचनैः आक्षिपति अम्ब किम् आदिशसि किम् आदिशसि इमिदानीं महादेव्य प्रभातकाले न सञ्जातः प्रातःकालिकं कार्यजातमिव सम्पादयसि प्रातःकालिकं कार्यजातं सम्पादयसि इदानीमपि चायपेष्य नास्ति कापि कथा अहो रोशन् चतयुस्माकम् अहो लल्युपता अयि एतावन्तव साहसं त्वं मामाशु पश्य नियन्त्रि दर्शयसि मां किं जातं कोऽयं कनु आडम्बर प्रातःकालदेव प्रातःकालिकं चायमिवं नास्ति का कथा चायपानिष्ठे दुर्मिदानि अनया दुष्टे य चाय भजनानि एतत् सर्वं कथितमनय नाम एतत् कथितं पितः पश्यत पश्यत अशदोराज्ञम् अस्य दुस्साहसम् अम्ब पिता नाम एतत् कथितं सत्यमेव सपामि नैत्वे न महान् सन्ततेव ज्वलतु ए किं क्रियते किं प्रचलति अत्र मञ्चुतेन महाभाग न किमपि अत्याहितम् इयम् अस्माकं स्वाधिष्ठितः रुग्णा वर्तते वयम् उपचारः कुर्मः उपचारः क्रियते युवयोः उपचारम् अहं करिष्ये सर्वम् अहं जानामि पुत्री त्वया कथं त्वमिह अम्बा मम उपनः त्रुटिते त्रुटितो पुस्तकमञ्जुषा च त्रुटितेति अध्यापिका मम कक्षाया निष्कासितवती अतो अहं गृहम् आगता मा रोदि पुत्री सर्वम् उपकरणं भविष्यति अम्बा मया दृष्टं यत् पितामहः पितामही च मार्यतः अतो अहं तावं तावं स्थानकं गत्वा पुरुषनिष्काय मया निवेदितम् त्वया अहं जाता मम सङ्कटं तु माम् उद्घृतवती प्रियं कृतं त्वया मे